मान्यः गणसदस्यः हितं मनोहारि च दुर्लभं वचः इति साप्ताहिकविषयम् अवलम्ब्य किञ्चित् प्रस्तूयते। इयं सूक्तिः किरातार्जुनीयमहाकाव्यस्य प्रथमसर्गे विद्यते। द्वितक्रीडायां पराजितः सन् राज्यभ्रष्टः धर्मराजः द्वैतवने निवसति। तदानीं दुर्योधनः सम्यक् प्रजाः पालयति न वा, तस्मिन् प्रजाः अनुरक्ताः न वा, इदं सर्वं विज्ञातुम् एकं किरातं गुप्तचररूपेण हस्तिनापुरं प्रेषितवान्। ब्रह्मचारी वेषधारी सः किरातः दुर्योधनस्य राज्यस्य सर्वं वृत्तान्तं ज्ञात्वा युधिष्ठिरं प्रति आगतः। कटुसत्यकथनात् पूर्वं सः वनेचरः प्रथमं स्वामिनः युधिष्ठिरात् क्षमायाचनां करोति। युधिष्ठिरं सम्बोधयन् सः कथयति, हे राजन्, कार्येषु नियुक्तः भृत्यः न प्रतारणीयः। ये सेवकः राज्ञः पुरतः सत्यम् अर्थम् अनुक्त्वा मिथ्याभूतं स्तुतिपरकं मधुरवाक्यं कथयन्ति ते तु वञ्चनं कुर्वन्ति। अनेन प्रभुकार्यस्य हानिः भवति। स्वनियुक्तगुप्तचरमुखैः सत्यमेव सर्वे श्रोतुम् इच्छन्ति। अतः शत्रुः दुर्योधनस्य विषये मम सत्यभूतं वचनम् अप्रियं भवतु प्रियं वा भवतु, तत् क्षम्यताम्। यतः हितकरं तथैव मनोहरं वचनं दुर्लभं भवति इति अस्य वचनस्य तात्पर्यम्। लोके मधुरं वचनं सर्वेभ्यः सुखकारकं भवति। सर्वे मनुष्याः मधुरमेव वचनं श्रोतुम् इच्छन्ति, न तु कर्कशं। परन्तु मधुरं वचनं प्रायशः हितकरं न भवति, तथा हितकरं वचनं च श्रवणे मधुरं न जायते। अनयोः सांस्कृतिकः विरोधः दृश्यते। गुरुजनानां श्रेष्ठजनानां च उपदेशः हितकारी भवति, परन्तु शिष्यः तत् वचनं कर्कशम् आकलयन्ति। वस्तुतः गुरुजनानां कर्कशोपदेशं विना उन्नतिः असम्भवा। यतः सत्यं हितकरं च वचनं प्रायेण कर्कशं भवति, अतः एव मनुस्मृतौ सत्यं प्रियं च वक्तुम् उपदिष्टं। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात्, एषः धर्मः सनातनः। वस्तुतः एषः उपदेशः केवलं सिद्धान्ते एव तिष्ठति। व्यवहारे तु यत् सत्यं यत् हितकरं तद् अवश्यमेव कठोरं भवति। विभीषणस्य हितकरं वचनं रावणाय सुखकरं न जातं। यदि विभीषणस्य वचनं रावणेन श्रुतं स्यात् तर्हि तस्य कुलक्षयं न स्यात्। अस्मिन् श्लोके खलु सर्वत्र अयमेव विरोधः दृश्यते। यत् हितकरं मनोहारि च वचनं तत् सुदुर्लभम्। अतः एव भारवेः
उक्तिहियं सत्यमेव प्रतिभाति क्रियासु युक्तैर् नृपचारचक्षुषो न वञ्चनीयः प्रभवो नुजीभिः अतोऽर्हसि क्षन्तुम् असाधु साधुवाहितं मनोहारि च दुर्लभं वचः सर्वेभ्यो नमो नमः शुभरात्रिः।